तस्य जलदो ध्रुवस्य विश्वादिवो रोचनापप्रिवांसम् उक्षामहा अभिवक्षये अजरस्थस्थापितवोजर्विश्वः कुर्याः पदो निदधाति सानो रिहन्त्यूधो अरुषासो अस्य समानम् वत्समभिसञ्चरन्ति विश्वक्थेनो विचारतः सुमेके अनववृत्याम् अत्र नोमिमाने विश्वान्केताम् अधिमहो दधाने धीरासः पदम् कवयो नयन्ति नानाहृदा रक्षमाणाः दुर्गम् शिशासन्तः पर्यपश्यन्त सिन्धो माविलेभ्यो अभवत्सूर्योर्वेण्यः परिकाष्ठासु जेन्ययीरेण्यो महो अर्भाय जीवसे रुद्राजलभवत्सूरहेभ्यो गर्भेभ्यो मघवः विश्वदर्शतः तथा ते अग्ने सुजयम् राजोर्दासुर्वाजेभिरासुषाणाः उभेयत्तोकेतनजेदधानारदस्यान् रणयन्तदेवाः बोधा मे अस्य वचसोऽजमिष्ठमम् निष्ठस्य प्रभृतस्य स्वधावः ईयदित्वो अनुत्वो गृणादि वन्दारुस्ते धर्मम् वन्दे अग्ने ये वायवो मामते यन्ते अग्ने पश्यन्तो अन्धम् दूरिरादरक्षणम् करक्षणान् सुकृतो विश्ववेदादित्सन्तयत्रिभवो नागदेवो यो नो अग्ने अररिवाङ्गगायुरराजीवा वर्तयदिद्वयेन मन्द्रो गुरुः पुनरस्तुसो अस्मानो विशिष्टधर्मम् दुरुक्तैः उतवायः सहस्य प्रविद्वान् मर्तो मर्तम् वर्तयदिद्वयेन अतपायस्तवमानस्तुवन्तमग्ने वाकिम् नोदुरिराजधायीः मसीद्यैम् विष्टो मातरिस्वाहोदारम् विश्वाप्सुम् विश्वदेजम् नियन्तधर्मनुष्यासभिक्षस्वा अर्णचित्रम् बभूषे विभावम् यदा न विन्नतभन्तवन्माग्निर्वरूथम् ममतस्य चाकन् युषन्तविश्वान्यस्य कर्मोपस्तुतिम् भरमानस्य कारो नित्ये चिन्नुयम् सदने च गृभ्रे प्रशस्तिभिर्दधिरे यज्ञयासः प्रसूनायम् च गृभयम् दयिष्टामश्वासो नरस्योरारहाणाः पुरूणीदस्मो निरीयादिजम् भैराद्रो च देवनः विभावाः आदस्य वागो अनोगादिशोतिरस्तुर्न सर्यामसनामनुद्योन् नयम् विपभो नरेषण्यभो गर्भे सन्तम् रेषणारेषयन्ति अन्धाः पश्यानदभन्नभिक्षा नित्यासुनीम् प्रेतारो अलक्षन् महस्य राजयेष ते पथिर्दन्निनजिनस्य वसूनः पदः उपद्रजम् तमद्राजो विधन्नित् स यो मृडा नराम् नरोदस्योऽस्रवोभिरस्ति जीवपीतसर्गः प्रजस्तस्रानस्य श्रीतयोनौ आयः पुरम् नार्मिणीपदी देदत्यः कविर्नभन्यो ओ नार्वा सूरो नरुरुक्वाम् छदात्मा अभिद्विजन्मात्रीरोचनानि विश्वारजांसि सुजानो अस्तात् कोशायुजुष्टो अपांसधस्थे अयम् सहोतायोद्विजन्मा विश्वादधे मार्याणि श्रवस्या मर्तो यो अस्मै सुदुगो ददास कृत्वा दास्वान्गो चेदिरग्ने तपस्विता तस्येव शरणामहस्य व्यालिनस्य धनिनः प्रहोषे चितरवृणः
कदाचन प्रजिगतो अदेवयोः स चन्द्रो विप्रवर्ज्यो ममो राधम् तमो दिवि प्रेत्ते अग्ने वनुषस्याम मित्रम् नयम् सिंयागोषु गव्यमस्वाध्यो विदधे अप्सुजीजनन् अरेजेताम् रोदसीपाजसा गिरात् प्रतिप्रियम् जलञ्जनुरामवाः यच्छद्वाहम् गुरुमीलस्य सोमिनः प्रमित्रा सोनदधिरे स्वाहुवाः क्रतुम् विदतम् गातुमच्चतभुतश्रुतम् वृषणापश्चावतः आवाहम् भूषान् क्षिरयोजन्मरोदस्य प्रवाच्यम् वृषणादक्षसे महे यदि मृता जगतो जगर्वते प्रोत्रजासिम्याः वीतो अध्वरम् प्रसाक्षिरसुरजामहि प्रजर्दावानामृतमाघोषतो बृहत् युवम् दिवो गृहतो रक्षमाभुवम् कान्नधुर्युपयुञ्जाते अवः मही अत्र महिनावारमृण्मतो रेण वस्तुजहासग्मम् धेनवाः स्वरम् दिलावूपरदादिसूर्यमानिमृताकुलसस्तक्ववीरीव आमृताय केशिनीरनूषतमित्रयत्रवरुणगातुमर्चतः अपद्मनाः सृजतम् पिन्वतम् धियो जिवम् विप्रस्य मन्मनामिरज्यतः यो वाहम् यज्ञैः स समानो हतसदिगविर्होता यजति मन्मसाधनः स्वाहनम् गच्छतो वीतो अध्वरमच्छागिरस्वलिङ्गम् तमस्मयो यज्ञैः प्रथमा गोभीरञ्जधर्ताः मानामनसो न प्रयुक्तिषु मन्मना संयता गिरो दृप्यता मनसा रेवताः साथे रेवत्वयो ददाथे रेवताः साथे नराः मायाभीरितभूतिमाहीनम् वाञ्जागोहभिर्नोत सिन्धवो न देवत्वम् पनयो नानसुर्मघम् युवम् वस्त्राणि पीवसावसाथे गोरच्छिद्रामन्दवो हसर्गाः अवादिरतमृतानि विश्वऋतेन मित्रावरुणासुचेते एतच्चनद्भो विचिकेतदेषाम् सत्यो मन्त्रः कविशस्तरुधावान् हन्ति चतुरस्य रुक्रो देवरिलोह प्रथमाजूर्यन् अपादेति प्रथमा भद्वतीनाम् कस्तद्वाहम् मित्रावरुणाचिकेत गर्भो भारम्भरत्याचीदस्य ऋतम् विभक्तिनृतन्नितारील् प्रयन्तमित्परिजानम् कनीनाम् पश्यामसिनोपनिपद्यमानम् अनवप्रज्ञाविततावसानम् प्रियम् मित्रस्य वरुणस्य धाम नस्तो जातो अनभीरुरर्भाकनिक्रदत्वदयदूर्ध्वसाहानो अतयितम् ब्रह्मजुजुषुर्युवानः प्रमित्रे धाम वरुणे गृणन्ताः आहेन वो मामतेजमवन्तीर्ब्रह्मप्रियम् देवजान् स्वस्मिन्नुहरन् भिक्षेत वयुनानि विद्वानासा विवाहसन्नदीति पुरुष्येत् आवाम् मित्रावरुणा हव्यजुष्टिम् नमसा देवावसाववृज्याम् अस्माकम् ब्रह्मपृतनासु दह्या अस्माकम् वृष्टिर्दिव्यासु भारा इदामेवामहसजोषाः हव्येभिर्मित्रावरुणानहोभिः ृदस्नो अधयत्वामस्मे अध्वर्यवो नदीभिर्भरन्ति तस्तु दर्वान्धामनप्रयुक्तिरयामि मित्रावरुणासु वृत्तिः विनक्तिजग्वाम् विदधे होदासुम्नम् वाम् सूरवृषणाभिलक्षणम् दीपाय धेनुरदीदर्भृताय जनाय मित्रावरुणाः विद्ये दियत्वाम् विदधे समर्याम् सरातौ व्योमानुषो न होता
उतवाम् भिक्षुमध्यास्वन्धो गावापश्च पीपयन्त देवी उतो नो अस्य पूर्यः पतिर्दम् वीतम् पादम् प्रजासमुश्रियायाः कृष्णार्णवम् वीर्याणि प्रबोधम् यः पार्थिवानि विभमे रजांसि यो अस्कभाजदुत्तरम् सधस्थम् विचक्रमाणस्त्रेदोरुगायः तदकृष्णस्तमते वीर्येण मृगो न भीमः कूचरोगीरिष्ठाः यस्याऋषु विक्रमणेष्वधिक्षयन्ति भुवनानि विश्वाः प्रविष्णवे सूषमे तुमन्वगिरिक्षित गुरुगायाय वृष्णे यजिरम् दीर्घम् प्रजातम् सधस्थमेको विमहे त्रिभिरुत्पदेभिः यस्य त्रिपूर्णामधूना पदान्यक्षीयमाना स्वथजामदन्ति यवद्युधादो पृथिवीमुदत्यामेको दाधारभुवनानि विश्वाः तदस्य प्रियमपि पातो अस्याम् नरो यत्र देवजपो वदन्ति रुद्रमस्य हि बन्धुरिच्छा विष्णोः पदे परमे मध्वमुत्साह ताभाम् वास्तु अन्यस्पसिगमध्ये यत्र गावो भूरि शृङ्गा अयासाः अत्राहतदूरुगायस्य पृष्ठः परमम् पदमपभाति भूरि प्रभक्पान्तमन्धसोऽधियाजते महेशूराय विष्णवेनार्चना यासानूनि पर्वतानामदाभ्यामहस्तश्चतुरर्वदेव साधुना शेषमित्था समरणम् सिमीवतोरिन्द्राः विष्णो सुतपाभामुष्यति यावत्याय प्रतिधीयमानविकृशानो रसनामोरुष्यथाः आयीम् वर्धन्ति मह्यस्य पुंस्यन्ति मातरा नयति वेदसे भुजे तथाधिपुत्रो परम् परम् पितुर्नाम तृतीयमधीरोचने दिवः तत्तदितस्य पुंस्यम् गृणीमशीलस्य त्रातुरऋणस्य मीलुषाः यः पार्थिवानि त्रिभिरुद्विगामभिरुक्रमिष्टोरुगायाय जीवसे देवितस्य क्रमणे स्वदृशो भिख्यायमत्यो भुरण्यति तृतीयमस्य न गिरादर्शति भजश्च न पदयन्तः पदत्रिणाः चतुर्भिः साकम् न बलिम् च नामभिश्चक्रम् न वृत्तम् यदीन्द्रलीविबले बृहच्छरीरो विमानऋक्वभिर्युवकुमारप्रत्येत्याहवम् भवामित्रो न सेव्यो घृतासु निर्विभूतद्युम् न ये भजावु सप्रथाः अथादे विष्णो विदुषाः चिदर्थ्यस्तोमो यज्ञश्चराढ्यो अविष्मता नः पूर्व्याय वेदसे नवीयसे सुमत्यानये विष्णवेदनासति यो जातमस्य महतो महि प्रभत्से दुःश्रवो गर्जुत्यम् चिदभ्यासत् तमुस्तोतारः पूर्णम् यथा विदरितस्य गर्भम् जनुषा विवर्तन आस्य जानन्तो नाम चिद्विवर्तनमहस्ते विष्णो सुमतिम् भजामहे तमस्य राजावरुणस्तमस्विना कृतम् सचन्तमारुतस्य वेदसा राधारदक्षमुत्तममहर्विदम् व्रजम् च विष्णस्य जीवाम् अपोर्नुते आयो विवाय सचथा जदैर्यलिन्द्राय विष्णः सुकृते सुकृत्तरः मेधा जन्मस्त्रिगतसार्यमृतस्य भागे यजमानमाभजत् अपोत्यग्निर्मौदे सूर्यो व्यूषाश्चन्द्राभह्यावो अर्चिषाः आयुक्षातमस्विना जातवेदथम् रासावीद्देवः सविता जगत्पृथक् यद्युञ्जाते वृषणमश्विनारहम् घृतेन नो मधूना क्षत्रमुक्षतनम् अतस्माकम् ब्रह्मवृतनासु जिन्वतम् भजम् धनासूरसाता भजेमहि
सर्वाङ्क्रीचक्रो मधुवाहनो रथो जीराश्वो अस्मिनोर्यादुष्टूतः बन्धुरो भगवः विश्वसौ भगस्रन्नः पक्षत्रिपदे चतुष्पदे आनवोर्जम् वहतमश्विना युगम् मधुमत्यानः कसजामिमिक्षतम् राजस्थानिष्टन्नीरवाम् चिवृक्षतम् सेधतम् वेनो भवतम् सजामुवा युवम् गगर्भम् त्रिकदीर्घत्सो युवम् विश्वेषु भुवनेष्वन्तः युवमग्निम् च वृणना भवश्च वनस्पतीम् रश्विना वैराजेथाम् युवम् हस्तो भिडजा भेडजे विरसो हस्तो रथ्या आराध्येभिः अतो क्षत्रमधीधत्तमुग्रायो माम् नमिष्मान् मनसा ददासा वसुरम् नो अभिवादयमनाः हरि रुद्रानुर्वन्तु कृतन्तादसस्यतम् नो वृषणापभिष्टौ तस्राहयत्नेऽग्नौ सत्यो वाम् प्रयस्तस्राते अगमाभिरूति ओमानम् दासस्सु मदयेति तस्यैव सूयध्ये ते नमसा पदे गोः जिगतमस्मे रेवतीः पुरन्तीः कामप्रेणे मनसा चरन्ता युक्तो हयत्वाम् तौव्याय भेरुर्विमध्ये अर्णसोधायि वज्रः उपवामवः शरणम् गमेयम् सूरो राज्ञपदयभिरेवैः उपस्थितिनौ तथ्यमूरुष्येन्मामामिमेव तत्रिणी विदुग्धा मामामेधोदसदयश्चितोधान् प्रियत्वाम् बद्धस्मनिकादाधिक्षा नमागरन्नद्यो मातृतमादासायतीम् सुसमुग्धमबाधुः शिरो यदस्य त्रैतनो विदक्ष स्वयम् दासगुरो हंसावविघ्न दीर्घतमामथेजो जुर्वाञ्चमे युगे अपामर्थम् यतीनाम् ब्रह्मा भवति सारथिः प्रत्यावायज्ञे पृथिवीर्तावृथा मही स्तूले वितते नप्रचेतसा देवेभिर्ये देवपुत्रे सुतम् सेत्साधिया भार्याणि प्रभूषतः पुरवन्ये पितुरद्रुवो मनो मातुर्महिस्ततपस्तद्धवीमभिः सुरेतसा पितरा भूमचक्रसलुरप्रजायाः अमृतम् परीमभिः ये सूनभस्वपसुतम् स सोमही जग्यर्मातराः पूर्वजित्तये स्थातुश्च सत्यम् जगतश्च धर्माणि पुत्रस्य पाथः पदमद्मयाविनः ते मालिनो ममिरे सुप्रचेतसो जामीसयोनी मिथुना समोकसा नव्यम् नव्यम् तन्तुमातन्वते दिवि समुद्रे अन्तः कवयस्तु दीतयाः तद्रादो अद्य स विदुर्वरेण्यम् वयम् देवस्य प्रसवेमानामहे अस्मभ्यम् जावा पृथिवी सुचेतुना रयम् दत्तम् वसुमन्तम् सदग्निनम् ते हित्यावा पृथिवी विश्वसम् भुवरतावरीरजसोधारयत्कवि जन्मानि अन्तरीयते देवो देवी धर्मनासूर्यश्रुतिः पुरव्य च सा महिनी असस्तता पिता माता च भुवनानि रक्षतः श्रीकृष्णमेव पुष्ये एकरोदसी पिता यत्सीमभिरूपैरवासयत् सवर्ण्यः पुत्रः पित्रोः पवित्रवान् पुनातिधीरो भुवनानि मायया येनम् च कृष्णम् ऋणवम् सुरेतसम् विश्वाः शुक्रम् वयो अस्य दुक्षत अयम् देवानामपसामपस्तमोयो जजानरोदसी विश्वसम्भुवा यो ममेरुगसी शुक्रतूयजाजरे विस्कम्भरे विस्समार्ज
विश्रवाः क्षत्रम् याः वा पृथिवीदासतो बृहत् येनाभिवृष्टिस्ततनाम विश्वाः परायमोजो अस्मे रविन्वरम् किं वश्रेष्ठ किं जविष्ठो नहाज गन्तिमीयजे दूर्या अङ्गज्जरूजिवा ननिन्द्यमजमसंयो महाग्रोग्ने भ्रातर्गृणयद्भूतिमूलिमा एकम् चमसञ्चतुरः कृणोदन तत्त्वो देवा अब्रुवन्दद्भागमम् सौधन्वरायद्येव करिष्यत साकम् देवैर्यज्ञियासो भविष्यत अग्निम् दूतम् प्रति यदब्रवीतराश्वः कत्वो रथ बुधेह कत्वाः येन कत्वा युवसा कत्वा त्वानिक्रादरनूवः कृत्येवासि चक्रवाम् सर्वमस्तदा पृच्छतकेन भूत्यस्य दूतो न आजगन्मे यदावाक्यश्च मसाम् चतुरः कृतानादित्वष्टाज्ञाः सन्तर्ण्यानये अनामैनाग्निर्कष्टादितब्रवीच्चमसंजेते वपानमनिन्द्रिषो अन्यानामानि कृण्वते सुते सचाम् अन्यैरेणाम् कन्यानामभिस्मरत् इन्द्रो हरियुजे अस्ति नारदसम्बृहस्पतिर्विश्वरूपामुपाजत ऋभुर्विद्भावाजो देवाङ्गच्छतस्वसो यज्ञम् भागमेतन निश्चर्मणो कामरिणीतधीतिभिर्याजनम् तायुवसाताग्रेणोदन सौधन्वना अस्मदस्ममतक्षतयुक्ता रथमुपदेवायातन इदमोदकम् पीबदेत्य प्रवीतनेदम् बाघाविपदामुञ्जने जनम् सौधन्वनाजरितन्ने वर्यसतृतीये घासवने मादयाद्वै आपो भूजिष्ठादित्येको अब्रवीदग्निर्भूजिष्ठयित्यन्यो अब्रवीत् अतर्यन्तीम् बहुभ्यप्रेको अब्रवीदृतावदन्तश्च मसाङ्गविंसत श्रोणामेकाबुधकम् गामवाजति मांसमेकः विंसति सूनयावृतम् आयिमृजस्य कृतेको अपावरत्विंशत्पुत्रेभ्यः पितरापुपावतुः उद्वत्स्वस्मागणोदनातृणम् विवत्स्वस्य वस्यजानरः अगोह्यस्य यदसस्तना गृहे तदत्येतमृभवो नानुगच्छत सम्मेल्य यद्भुवना वर्यसस्वदत्पस्वित्ताद्या पितरावहासतुः असपदयः करस्रम्बाददेयः प्राब्रवीत्प्रोदस्मा अब्रवीतन शुक्वाम् सर्ववस्तदा वृक्षागोह्यकैतन्नो अभूभुदत् स्वानम् मस्तो बोधयितारमब्रवीत् संवत्सर इदमद्याभ्यर्थित दिवायातिमरुतो भूम्याग्निरयम् वातो अन्तरिक्षेण याति अद्भिर्यादिवरुणः समुद्रैर्युष्मान् इच्छन्दस्तमसो न पालः मानो मित्रो वरुणो अर्यमाजुरिन्द्रर्भुक्षा मरुतः परिख्यन् यद्वाजिनो देवजातस्य सप्ते प्रवक्ष्यामो विदधे वीर्याणि यन्निर्नजाले प्रसा प्रावृतस्य रातिम् गृहीताम् मुखतो नयन्ति सुप्रागजो वेव्यद्विश्वरूप इन्द्रापूष्णो प्रियमप्येदिपाथाः एरच्छागः पुरो अश्वेन वाजिना पूष्णो भागो नीयते विश्वदेव्यः प्रियम् यत्पूरो न समर्पदार्पत्ते देनम् सहस्रवसाय जिन्वति यद्भविष्यमृतसो देवजानम् धर्मानुषाः पर्यस्वन्वयन्ति अत्रागोष्ठः प्रथमो भागयेति यज्ञम् देवेभ्यः प्रतिवेदयन्नयः ओनाद्व
सर्जुरावाजाग्निमिन्दोग्रावग्राभपुतदं सासु विप्रः तेन यज्ञेन स्वरं कृतेन सृष्टेन भक्षणाः प्रीणध्वम् उपव्रस्कामुदरेयोपवाहाश्च शालं ये अश्वयूपाय दक्षति ये चार्वते पचनं संभरम् चिरो तेषामभिगोर्तिर्न इन्वति उपप्रागात् सुमन्मेधायमन्म देवानामासा उपवीतपृष्ठः अन्वेनं विप्राऋषयो वदन्ति देवानां पुष्टे च कृमासु बन्धुम् यद्वाजिनो धाम सन्तानपर्वतो यासीर्षण्यारसनारज्जूरस्य यद्वाघास्य प्रभृतवास्ये येतृणं सर्वादा ते अपि देवेष्वस्तु यदस्वस्य क्रविषो मक्षिका स यद्वा स्वरो स्वधीतो लिप्तमस्ति यद्भस्तयोस्वभितुर्यन्नकेषु सर्वादा ते अपि देवेष्वस्तु यदुपत्यमुदरस्य भवाति यामस्य क्रविषो गन्धो अस्ति सुकृतादच्छ मिदारः कृण्वन्तु तमेधम् श्रुतपाकम् पचन्तु यत्ते गात्रारग्निना वच्यमानादविशूलम् निगतस्यापधावति मादध्वोऽन्यावाश्रेषन्मातृणेषु देवेभ्यस्तदु सद्यो रातमस्तु ये बाह्यम् परिपश्यन्ति पक्वम् ये मागस्सुरनिर्हरेति ये चार्मतो मांसभिक्षामुपासतमुतो तेषामभिगोर्तिर्न इन्वतु यन्नीक्षणम् मांस्मजन्यामुखायामात्राणि योष्णासेचनानि तरूणामङ्गासूनाः परिभूढन्त्यश्वम् निक्रमणम् निषदनम् विवर्तनम् यच्च पट्वीः समर्वतः यच्च पपो यच्च घासिम् जघास सर्वादा ते अपि देवेष्वस्तु मात्वाग्निध्वनयेद्धूमगन्धिर्मोघाभ्राजन्त्यभिवित्तजग्धीः इष्टम् वीतमभिगोर्तम् वषत्कृतम् तम् देवासः प्रतिगृह्णन्त्यश्वम् यतस्वायवासमुपसृणम् च धीवासम् जाहिरण्यान्यस्मै सन्दानमर्वन्तम् पट्वीशम् प्रिया देवेष्वायामयन्ति यत्ते सा देवसा सुकृतस्य पाष्ण्याः वाकसजावातुतोद सुदेवता हविषो अध्वरेषु सर्वादा ते ब्रह्मणा सूदयामि चतुस्त्रिंशद्वाजिनो देवबन्धोर्वाङ्घ्रीरस्वस्य स्वधीतिः समेति अच्छिद्रागात्राः पदिनाः ऋणोद परस्परनुगुष्यापि सस्ता एकस्पष्टुरस्वस्यापि सस्तात्वायन्ताराः भवतस्तथा ऋतुः या ते गात्राणामृतुधा कृणोमिता विन्दानाम् प्रजोहोम्यग्नौ आत्मा तपत्प्रिय आत्मा प्रियन्तम् मा स्वधीतिस्तन्वा आदिष्टिपत्ते आदे गृध्रविसस्तादिगायच्छिद्रागात्राण्यसिनामिथूगः न मापूजेतम् व्रीयसे नरिष्यसि देवा इलेषि पतिभिः सुखेभिः अधीते युञ्जावृषादि अभूतामुपास्ताद्वाजी धुनिरासभस्य श्रव्यम् नो वाजीश्वस्यम् पुंसः पुत्रान् उत विश्वापुषम् रयिम् नागास्पम् नो अदीतिष्कृणोदक्षत्रम् नो अश्वो वनताम् अभिष्माने हिरक्रन्दः प्रथमम् जायमानभुज्याम् समुद्रादुतभामुरीषात् सेनस्य पक्षहरिणस्य बाहूपस्तुत्यम् मही जातम् ते अर्वन् इमेन दत्तम् कृतयेन मायुनगिन्द्रायेनम् प्रथमो अध्यतिष्ठत् सर्वो अस्य रसनाम गृह्णात् सूरादस्वम् वसवो निरादष्ट
अधीयमो अस्यादित्यो अर्वन्नसि कृतो गुह्येन व्रतेन असि सोमेन समया विवृक्त आहुस्ते त्रीणि दिविबन्धनानि त्रीणि तावद्दिविबन्धनानि त्रीण्यप्सु त्रीण्यन्तः समुद्रे देवमेव रुणश्चान् सर्वं यत्रादाहुः परमञ्जनित्रम् इमा देवाजिन्नवमार्जनानि मा सभानां समितुर्विधाना अत्रा ते भद्रारसना पश्य मृतस्य विरक्षन्ति गोपाः आत्मानं ते मनसारातजानामवो दिवापतयन्तं पतङ्गम् शिरो अपश्यम् पथिभिः सुखेभिररेणुभिर्जयमानम् पतद्रि अत्रा ते रूपमुत्तममपश्यन्तीषमानमिषापदेगो यदा देवत्तो अनुभोगमानलादित्यशिक्षपोषधीरजीवः अनुद्वारसो अनुवर्यो अन्नगावो नभगः कनीनाम् अनुप्रादासस्तव सख्यमीयुरनो देवामविरे बीजन्ते हिरण्यशृङ्गो यो अस्य पादामनो जभावरजिन्द्र आसीत् देवाजितस्य विरज्यमाजन्त्यो अर्वन्तम् प्रथमो अध्यतिष्ठत् ईर्मान्तासस्सिनीकमध्यमासः संसूरनासो दिव्यासो अत्याः हंसाजीवश्रेणिसो यतम् ते यथाक्षेषुर्दिव्यमज्ममस्वाः तव शरीरम् वद यष्पर्वन्तव चित्तम् वाताजिभद्रजीवान् तव शृङ्गानि विष्ठीता पुरुत्रारण्येषु जर्भूराणाचरन्ति उपप्रागाच्छसनम् वाज्यर्वादेवद्रीजामनसायीध्यानः अजः पुरोणीयते नाभीरस्यानो पश्चात्कवयो यन्ति रेभाः उपप्रागात् परमम् यत्सदस्तमर्वाच्चापितरम् मातरम् च अद्या देवान् जुष्टतमो हि गम्यासास्ते दासुदेवार्याणि अस्य वामस्य फलितस्य होदस्तस्य भ्राता मध्यमो अस्य स्नाः तृतीयो भ्राता घृतपृष्टो अस्यात्रावस्यम् विस्पतिम् सप्तपुत्रम् सप्तयुञ्जन्ति रथमेकचक्रमेको अश्वो वहति सप्तनामा तृणाभिचक्रमचरमनर्वम् यद्रेवा विश्वाभुवनाधितस्तु इमाम् रथमधिजे सप्ततस्तः सप्तचक्रम् सप्तमहन्त्यस्माः सप्तस्पृशारो अभिसन्नवन्ते यत्र गवाम् निहिता सप्तनाम ओदजविषप्रथमम् जायमानमस्सन्वन्तम् यदनस्था विभर्ति भूम्यासुरसृगात्मात्मस्मित्वो विद्वाम् समुपगात् प्रष्टुमेतत् माकम् पृच्छामि मनसा बीजानम् देवानामेनानिहिता पदानि वत्से भष्टयेधि सप्ततन्तून्दितद्विरे कवचमो तवाहु अधिविद्वान् चिकिदुषस्ति तत्र कवीन् पृच्छामि विद्वनेन विद्वान् निजस्तस्थम् भरणिपालजाम् सिजस्य रूपे किमपि स्मिदेकम् इलप्रविद्विजयी मङ्गवेदास्य वामस्य निहितम् पदम् वेः शीर्ष्णः क्षीरम् दुःप्रदे गावो अस्य बभ्रिम्बसानामुदकम् पदावुः माता पितरमृतावभाजतीत्यग्रे मनसा संविजग्रे साभीवत्सर्गर्भरदानि विद्धानवस्वन्तजिदूपवाकमीयोः युक्ता माताजीध्वरिदक्षिणाया अतिष्ठद्गर्भो वृजनेष्वन्तः अमीमे त्वत्सो अनुगामपश्यद्विश्वरूप्यम् दृशयोजनेषु तिस्रो मातृस्त्रीन् पितॄन् बिभ्रते पूर्वस्तस्थौमेमवक्लापयन्ति मन्त्रयन्ते दिवो अमुष्य वृष्टे विश्वविदम् वाचमविश्वमिन्वा
द्वादशानं नैतज्जराजवर्वर्ति चक्रं परित्यामृतस्य आमुद्रा अग्ने मिथुनासो अत्र सप्तशतानि विंशतिश्च दशसुः पञ्चवादं पितरं द्वादशाकृतिं दिवाहुपरे अर्थे पुरीषिणम् तथेवे अन्योपरे विचक्षणं सप्तचक्रे शलराहुरर्पितम् पञ्चारे चक्रे परिवर्तमाने तस्मिन्नादस्थुर्भुवनानि विश्वाः तस्य नाक्षस्तप्यते भूरिभारस्वनादे मनसीर्यते सनाभिः सनेमि चक्रमजरं विवावृतमुत्थानायां दशयुक्ता वहन्ति सूर्यस्य चक्षुरजसैत्यावृतं तस्मिन्नार्पिता भुवनानि विश्वाः साकञ्जानां सप्तशमाहुरे गजं षडिज्यमार्षयो देवजाजिति येषामिष्टानि विहितानि धामसस्थात्रेणेदन्ते विकृतानि रूपसः स्त्रियः सतीस्ताम् भूमे पुंसाहुपस्य दक्षन्नान्न विचेददन्तः कवैर्यः पुत्रस्य यीमाचिकेतयस्तावीजानात् स पितुष्पिता सत् परेण परयेणावरेण पदावत्सं बिभ्रति गौरुतस्तात् सा गद्रीजीकां सिदर्थं परागात्मस्वित्सूतेन यूथे अन्तः परेण पितरं यो अस्यानुवेद परयेणावरेण कवीयमानः कलिह प्रवोचद्देवं मनः कुतो अधिप्रजातम् ये अर्वाङ्गस्ताम् उपराजाहुर्ये पराङ्गस्ताम् को अर्वाच आहुः इन्द्रश्च यागत्वतः सोमतानि धुरानयुक्ता रजसो वहन्ति वासु पर्णा सयुजा सखाजा समानम् वृक्षम् परिषस्वजाते तयोरन्यः पित्वलम् स्वाध्वत्तरस्मन्नन्यो अभिजागसीति सुपर्णामृतस्य भागमनीवेशं विदधा विस्मरन्ति इनो विश्वस्य भुवनस्य गोपाः समाधिरः पाकमत्राविवेश यस्मिन् वृक्षे मध्वतः सुपर्णानि विशन्ते सुपते चादिविश्वे तस्येताहुप्यफलं स्वात्वग्रे तन्नोन्न सद्यः पितरं न वेद गायत्रे अधिगायत्र माहीतं त्रैष्टुभाद्वात्रैष्टुभन्निरदक्षत जगज्जगत्याहीतं पदं जयुक्तद्विदुस्ते अमृतत्वमानसो गायत्रेण प्रतिमिमीते अर्कमर्केण सामत्रैष्टुभेन वाकम् वाकेन वाकं द्विपदा चतुष्पदाक्षरेण मिमते सप्तवाणीः जगता सिन्धुम् दिव्यस्तभायत्र सन्तरे सूर्यम् पर्यपश्यत् गायत्रस्य सविधस्तिस्राभस्तुतो मह्ना प्ररीरिते महित्वा उपह्वये सुसुधाम् धेनुमेताम् सुभस्तो गोधुपुततो हतेनाम् श्रेष्ठम् समम् सविता सा विषन्नो भीद्धो कल्मस्तदृशु प्रवोचम् गणपतिव सुपत्नीवसूनाम् वत्समिच्छन्ति मनसाभ्यागात् दुरामश्विभ्याम् वयो अग्नेयम् सावद्धताम् महते सौभगाय गौरवीमेतनु वत्सम् विशन्तम् मूर्धानम् लिङ्गकृणोन्मादबाहु श्रुत्वानम् घर्ममभिमावसानामिमातिमायुम् भजते पयोभिः अयम् सतिम् तेजेन गौरवीवृतामिमादिमायुम् धसनावधिश्रुता सादित्यभिर्निहितकारमत्यम् विद्युद्भवन्ति प्रतिमौरिमौहद अनच्छये दुरगातु जीवमेतद्ध्रुवम् मध्यापस्यानाम् जीवो मृतस्य चरति स्वधाभिरमत्यो मध्ये नासयोनिः अपस्यम् गोपामनी पद्यमानमाच पराच पथिभिः सरन्तम्
सद्रीजीर्वसानावरीवत्तिभुवनेष्वन्तः ययीश्चकारणसो अस्य वेदययीम् तदर्शहिर्गिन्नु तस्मात् समादर्यो नापरीवीतो अन्तर्बाहुः प्रजानिर्विधिमाविवेश यौर्मे पिता जनितानाभिरत्र बन्धुर् मे माता पृथिवी महीयम् उत्तानयोस्तम्भो ओर्योनिरन्तरत्रा पिता दोहितुर्गर्भमाधात् पृच्छामि त्वापरमन्तम् पृथिव्या पृच्छामि यत्र पुमानस्य नाभिः पृच्छामि त्वा कृष्णो अश्वस्य रेतः पृच्छामि वाचः परमम् व्योम इयम् वेदिः परो अन्तः पृथिव्या अयम् चैत्यो पुमानस्य नाभिः अयम् सोमो कृष्णो अश्वस्य रेतो ब्रह्मायम् वाचः परमम् व्योम सप्तार्धगर्भाभुवनस्य रेतो विष्णोस्तिष्ठन्ति प्रतिशाविधर्मणि तेभिर्मनसा देवी पश्चितः परिभुवः परिभवन्ति विश्वताः न विजानामि यदि भेदमस्मिन्यः सन्नद्धो मनसा चरामि यदामागम् प्रथमजा ऋतस्यादित्वाचो अश्नु मे भागमस्याः अपाङ्गाङ्गेति स्वदया गृभीतो मत्यो मध्ये नासयोनिः तास्वन्ताविषूचीनाः विजन्तान्या अन्यम् चिक्यर्ननिचिक्यरण्यम् निजो अक्षरे परमे व्यो मन्यस्मिन् देवादिविश्वे निषेदुः यस्तन्न वेद किमृषकरिष्यति तद्विदस्तजिमे समासते भगवतीः भूयासो वयम् भगवन्तस्याम अद्भिर्णमग्ने विश्वदानीम् पिबसुद्धमो भयमाचरन्ति गौरीर्मे मायसलिलानि दक्षत्येकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूवुषी सहस्राक्षरा परमे व्योमन् तस्याः समुद्राधिविक्षरन्ति तेन जीवन्ति प्रतिशतस्रः तदाक्षरत्यक्षरम् तद्विश्वमुपजीवति शकमयम् धूममारादपस्यम् विषूपदा परजेनापरेण उक्षाणम् कृष्णीमभजन्त वीरास्तानि धर्माणि प्रथमान्यासन् केशिन ऋतुधा विदक्षते संवत्सरेव पतये गजेषाम् विश्वमेको अभिदष्टे सचेभर्त्रादिरेकस्य ददृशेन रूपम् चत्वारिवात्परिमिता पदानि तानि विदुर्ब्राह्मणायेव भीषिणाः गुहात्रीनि निहितानेऽङ्गयन्ति तुलीयम् वाचो मानुष्याः वदन्ति इन्द्रम् मित्रम् वरुणमग्निमाहुरथो दिव्यस्य सुपर्णो गरुत्पाहान् एकम् सद्विप्रा बहुधा वदन् यज्ञम् यमम् आदरिष्वानमाहुः